जय श्रीराम श्री सीतारामाभ्यां नमः। श्रीमद्वाल्मीकि रामायणము బాలకాండము 3వ సర్గము రామాయణ కావ్య కథా సంగ్రహము। శ్రుత్వా వస్తు సమగ్రం తత్ ధర్మాత్మా ధర్మ సంహితం వ్యక్తమన్వేషతే భూయో యద్వృత్తం తస్య ధీమతః ఉపస్పృశ్యోదకం సమ్యక్ మునిస్థిత్వా కృతాంజలిః प्राचीनाग्रेषु दर्भेषु धर्मेणान्वेषते गतिं रामलक्ष्मणसीताभिः राज्ञा दशरथेन च सभार्येण सराष्ट्रेण यत्प्राप्तं तत्र तत्त्वतः हसितं भाषितं चैव गतिर्या यच्च चेष्टितं तत्सर्वं धर्मवीर्येण यथावत् सम्प्रपश्यति स्त्रीतृतीयेन च तथा यत्प्राप्तं चरतावने सच्च रामेण तत्सर्वं चान्ववैक्षत ततः पश्यति धर्मात्मा तत्सर्वं योगमास्थितः पुरा यत्तत्र निर्वृत्तं पाणावामलकं यथा तत्सर्वं तत्त्वतो दृष्ट्वा धर्मेण सह महाद्युतिः अभिरामस्य रामस्य चरितं कर्तुमुद्यतः कामार्थगुणसंयुक्तं धर्मार्थगुणविस्तरं समुद्रमिव रत्नाढ्यं सर्वश्रुतिमनोहरं स यथा कथितं पूर्वं नारदेन महर्षिणा रघुवंशस्य चरितं चकार भगवान् ऋषिः जन्म रामस्य सुमहत् वीर्यं सर्वानुकूलतां लोकस्य प्रियतां क्षान्तिं सौम्यतां सच्चशीलतां नानाचित्रकथाश्चान्याः विश्वामित्रसमागमे जानक्याश्च विवाहञ्च धनुषश्च विभेदनं राम राम विवादञ्च गुणान्दाशरथेस्तथा तथाभिषेकं रामस्य कैकेय्या दुष्टभावताम् विघातं चाभिषेकस्य राघवस्य विवासनं राज्ञः शोकविलापञ्च परलोकस्य चाश्रयं प्रकृतीनां विषादञ्च प्रकृतीनां विसर्जनं निषादाधिपसंवादं सूतोपावर्तनं तथा गङ्गायाश्चापि सन्तारं भरद्वाजस्य दर्शनं भरद्वाजाभ्यनुज्ञानात् चित्रकूटस्य दर्शनं वास्तुकर्मनिवेशञ्च भरतागमनं तथा प्रसादनञ्च रामस्य पितुश्च शल्यक्रियां पादुकाग्र्याभिषेकञ्च नन्दिग्रामनिवासनं दण्डकारण्यगमनं विराधस्य वधं तथा दर्शनं शरभङ्गस्य सुतीक्ष्णेन समागमम् अनसूयासहास्यामप्यङ्गरागस्य चार्पणम् अगस्त्यदर्शनं चैव जटायोरभिसङ्गमम् पञ्चवट्याश्च गमनं शूर्पणख्याश्च दर्शनं शूर्पणख्याश्च संवादं विरूपकरणं तथा वधं खरत्रिशिरसोः उत्थानं रावणस्य च मारीचस्य वधं चैव वैदेह्याहरणं तथा राघवस्य विलापञ्च रुद्रराजनिबर्हणं कबन्धदर्शनं चैव पम्पायाश्चापि दर्शनं शबर्यादर्शनं चैव हनुमद्दर्शनं तथा विलापं चैव पम्पायां राघवस्य महात्मनः ऋष्यमोकस्य गमनं सुग्रीवेण समागमं प्रत्ययोत्पादनं सख्यं वालिसुग्रीवविग्रहम् वालिप्रमथनं चैव सुग्रीवप्रतिपादनं ताराविलापं समयं वर्षरात्रनिवासनं कोपं राघवसिंहस्य बलानाम् उपसंग्रहं दिशः प्रस्थापनं चैव पृथिव्याञ्च निवेदनम् अङ्गुलीयकदानञ्च वृक्षस्य बिलदर्शनं
प्रायोपवेशनं चापि सम्पातेश्चापि दर्शनं पर्वतारोहणं चैव सागरस्य च लङ्घनं समुद्रवचनाच्चैव मैनाकस्य च दर्शनं राक्षसीतर्जनं चैव छायाग्राहस्य दर्शनं सिंहिकायाश्च निधनं लङ्कामलयदर्शनं रात्रौ लङ्काप्रवेशं च एकस्यापि विचिन्तनम् आपानभूमिगमनम् अवरोधस्य दर्शनं दर्शनं रावणस्यापि पुष्पकस्य च दर्शनम् अशोकवनिकायानं सीतायाश्चापि दर्शनम् अभिज्ञानप्रदानं च सीतायाश्चाविभाषणं राक्षसीतर्जनं चैव त्रिजटास्वप्रदर्शनं मणिप्रदानं सीतायाः वृक्षभङ्गं तथैव च राक्षसीविद्रवं चैव किङ्कराणां निबर्हणं ग्रहणं वायुसूनोश्च लङ्कादाहाभिगर्जनं प्रतिप्लवनमेवाथ मधूनां हरणं तथा राघवाश्वासनं चापि मणिनिर्यातनं तथा सङ्गमं च समुद्रेण नळसेतोश्च वन्धनं प्रतारं च समुद्रस्य रात्रौ लङ्कावरोधनं विभीषणेन संसर्गं वधोपायनिवेदनं कुम्भकर्णस्य निधनं मेघनादनिबर्हणं रावणस्य विनाशं च सीतावाप्तिं हरेः पुरे विभीषणाभिषेकं च पुष्पकस्य च दर्शनम् अयोध्यायाश्च गमनं भरतेन समागमं रामाभिषेकाभ्युदयं सर्वसैन्यविसर्जनं स्वराष्ट्ररञ्जनं चैव वैदेह्याश्च विसर्जनम् अनागतं च यत्किञ्चित् रामस्य वसुधातले तच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे तृतीयः सर्गः। जय श्रीराम।